श्रीशङ्कराचार्यविरचित शिवपञ्चाक्षरनक्षत्रमालास्तोत्रम्। श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय। धामलेशधूतकोकबन्धवे नमः शिवाय। नामशेषिता नमद्भवान्धवे नमः शिवाय। पामरेतर प्रधानबन्धवे नमः शिवाय। कालभीतविप्रबालपालते नमः शिवाय। शूलभिन्नदुष्टधक्षपालते नमः शिवाय। मूलकारणाय कालकालते नमः शिवाय। पालयाधुना दयालवालते नमः शिवाय। इष्टवस्तुमुख्यदानहेतवे नमः शिवाय। दुष्टदैत्यवंशधूमकेतवे नमः शिवाय। सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय। अष्टामूर्तये वृषेन्द्रकेतवे नमः शिवाय। आपदद्रिभेदटङ्कहस्तते नमः शिवाय। पापहारि दिव्यसिन्धुमस्तते नमः शिवाय। पापदारिणे लसन्नमस्तते नमः शिवाय। शापदोषखण्डनप्रशस्तते नमः शिवाय। व्योमकेशदिव्यभव्यरूपते नमः शिवाय। हेममेदिनीधरेन्द्रचापते नमः शिवाय। नाममात्रदग्धसर्वपापते नमः शिवाय। कामनैकतानहृद्दुरापते नमः शिवाय। ब्रह्ममस्तकावलीनिबद्धते नमः शिवाय। जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय। ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय। जिह्मकालदेहदत्तपद्धते नमः शिवाय। कामनाशनाय शुद्धकर्मणे नमः शिवाय। सामगानजायमानकर्मणे नमः शिवाय। हेमकान्तिचाकचक्यवर्मणे नमः शिवाय। सामजासुरङ्गलब्धचर्मणे नमः शिवाय। जन्ममृत्युघोरदुःखहारिणे नमः शिवाय। चिन्मयैकरूपदेहधारिणे नमः शिवाय। मन्मथोनथावपूर्तिकारिणे नमः शिवाय। सन्मयोगताय कामवैरिणे नमः शिवाय। यक्षराजबन्धवे दयालवे नमः शिवाय। दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय। पक्षिराजवाहहृच्छयालवे नमः शिवाय। अक्षिफालवेदपूततालवे नमः शिवाय। दक्षहस्तनिष्ठजातवेदसे नमः शिवाय। अक्षरात्मने नमद्भिद्रौजसे नमः शिवाय। दीक्षितप्रकाशितात्मतेजसे नमः शिवाय। उक्षराजवाहते सतां गते नमः शिवाय। राजताललेन्द्रुसानुवासिने नमः शिवाय। राजमाननित्यमन्दहासिने नमः शिवाय। राजकोरकावतं सभासिने नमः शिवाय। राजराजमित्रता प्रकाशिने नमः शिवाय। दीनमौनवालिकामधेनवे नमः शिवाय। सूनबाणदाहकृच्छ्रीशानवे नमः शिवाय। स्वानुरागभक्तरत्नसानवे नमः शिवाय। दानवान्धकारचण्डभानवे नमः शिवाय। सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय। सर्वदेवतागणातिशायिने नमः शिवाय। पूर्वदेवनाशसंविधायिने नमः शिवाय। सर्वमन्मनोजभङ्गदायिने नमः शिवाय। स्तोकभक्तितोऽपि भक्तपोषिणे नमः शिवाय। माकरन्दसारवर्षिभाषिणे नमः शिवाय। एकबिल्वदानतोऽपि तोषिणे नमः शिवाय। नैकजन्मपापजालशोषिणे नमः शिवाय। सर्वजीवरक्षणैकशीलिने नमः शिवाय। पार्वतीप्रियाय भक्तपालिने नमः शिवाय। दुर्विदग्धदैत्यसैन्यजारिणे नमः शिवाय। शर्वरीशधारिणे कपालिने नमः शिवाय। पाहि मामुमामनोज्ञदेहते नमः शिवाय। देहि मे वरं सिताद्रिगेहते नमः शिवाय। मोहितर्षिकामिनी समूहते नमः शिवाय। स्वेहितप्रसन्नकामदोहते नमः शिवाय। मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय। गङ्गया तरङ्गितोत्तमाङ्गते नमः शिवाय। सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय। अङ्गजारये करे कुरङ्गते नमः शिवाय। ईहितक्षणप्रदानहेतवे नमः शिवाय। आहिताग्निपालकोक्षकेतवे नमः शिवाय। देहकान्तिधूतरौप्यधातवे नमः शिवाय। गेहदुःखपुञ्जधूमकेतवे नमः शिवाय। त्रक्षदीनसत्कृपाकटाक्षते नमः शिवाय। दक्षसप्ततन्तुनाशदक्षते नमः शिवाय। वृक्षराजभानुपावकाक्षते नमः शिवाय। रक्षा मां प्रपन्नमात्र रक्षते नमः शिवाय। न्यङ्कुपाणये शिवङ्कराय ते नमः शिवाय। सङ्कटाब्धितीर्णकिङ्कराय ते नमः शिवाय। कङ्कभीषिताभयङ्कराय ते नमः शिवाय। पङ्कजाननाय शङ्कराय ते नमः शिवाय। कर्मपाशनाशनीलकण्ठ ते नमः शिवाय। शर्मदाय वर्यभस्मकण्ठ ते नमः शिवाय। निर्ममर्षिसेवितोपकण्ठ ते नमः शिवाय। कुर्महेन तीर्णमद्विकुण्ठ ते नमः शिवाय। विष्टपाधिपाय नम्रविष्णवे नमः शिवाय। शिष्टविप्रहृद्गुहाचरिष्णवे नमः शिवाय। इष्टवस्तु नित्यतुष्टजिष्णवे नमः शिवाय। कष्टनाशनाय लोकजिष्णवे नमः शिवाय। अप्रमेय दिव्यसुप्रभावते नमः शिवाय। सत्प्रपन्न रक्षणस्वभावते नमः शिवाय। स्वप्रकाशनिस्तुलानुभावते नमः शिवाय। विप्रडिम्भदर्शतार्द्रभावते नमः शिवाय। सेवकाय मे मृडप्रसीदते नमः शिवाय।